वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निक महाभाष्ये नवमाह्निके अदर्शनं लोपः प्रत्ययस्य लुक्ष्लु लुपः इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति अदर्शनं लोपः, अदर्शन शब्दस्य लोपः प्रसज्येत, तद्वारणाय अर्थस्य संज्ञा इति वक्तव्यं किल इति प्रथमः आक्षेपः। द्वितीयः दोषः उक्तः इतरेतराश्रयता च। न केवलम् अर्थस्य संज्ञाकरणं किन्तु इतरेतराश्रय दोषोऽपि भवति इति अयं प्रथमः अंशः। द्वितीयः अंशः सर्वप्रसङ्गः सर्वस्य अन्यत्र अदृष्टत्वात् इति। सर्वप्रसङ्गः सर्वस्य अन्यत्र अदृष्टत्वात्। यदि कश्चन अंशः एकत्र दृश्यते, सः अंशः अन्यत्र न दृश्यते, अतः तत्रापि अदर्शनं वर्तते, तदानीम् अदर्शनस्य लोपसंज्ञायां तत्प्रयुक्तकार्याणि नाम प्रत्ययलोपे प्रत्ययलक्षणं, यदि प्रत्ययलक्षणं तत्प्रयुक्तकार्याणि प्राप्नुयुः इति शङ्का कृता। तस्य परिहारः पाठ्यांशे प्रस्तोष्यते। तृतीयः अंशः प्रसक्तस्य अदर्शनम् उक्तदोषवारणाय किमुक्तं? प्रसक्तस्य अदर्शनं षष्ठीस्थाने योग इति सूत्रात् स्थाने इत्यनुवर्तते, स्थानञ्च प्रसङ्गः, अतः प्रसक्तस्य अदर्शनं लोपः। यदि प्रसक्तस्य अदर्शनं लोपः इत्युच्यते, पुनः तत्र ग्रामणीः ग्रामणीः अनः प्रसङ्गे क्विप् तत्र विधीयते, नेत्वप्रयुक्तकार्यं कुतो न भवति। एवं रीत्या तत्र विचारः प्रवृत्तः। चतुर्थः अंशः प्रत्ययस्य लुक्ष्लु लुपः इति सूत्रम्। तस्मिन् सूत्रे प्रत्ययग्रहणं किमर्थम् इति तस्य प्रयोजनमुक्तं। तद्धितलुकि कंसीय परशव्ययोः लुकि च गो प्रकृतिनिवृत्त्यर्थम् इति। तद्धितलुकि गोः लुक् प्राप्नोति, एवं कंसीय परशव्ययोः प्रकृतेः लुक् प्रसज्येत, एतन्निवृत्त्यर्थं प्रत्ययग्रहणम् इति। पञ्चमः अंशः तद्धितलुकि एवं तत्र दोषद्वयमुक्तं। गोः निवृत्त्यर्थं कंसीय परशव्ययोः प्रकृतिनिवृत्त्यर्थम् इति। तादृशप्रयोजनद्वयं निरस्तम्। षष्ठः अंशः षष्ठीनिर्देशार्थत्वं। प्रत्ययस्य यत्र प्रथमानिर्दिष्टं वर्तते तत्र षष्ठ्यन्तस्य अपेक्षा वर्तते। षष्ठ्यन्तस्य अपेक्षा कुतः? षष्ठीस्थाने योग तस्य सम्पादनाय। यदि प्रथमानिर्दिष्टं वर्तते तर्हि षष्ठीस्थाने योग न प्रवर्तेत, तदर्थं प्रत्ययस्य इति षष्ठीनिर्देशार्थत्वम् इति। तस्यापि निरासः कृतः। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः अदर्शनं लोपः। तत्र अदर्शनशब्दस्य लोपसंज्ञा प्राप्नोति, तद्वारणाय अर्धकरणम्
नाम अदर्शनशब्दार्थस्य लोपसंज्ञा इति तत्र आक्षेपः कृतः। तदनन्तरम् इतरेतराश्रयदोषः प्रसज्येत इति द्वितीयः आक्षेपः कृतः। सतः अदर्शनस्य लोपसंज्ञा, लोपसंज्ञया च अदर्शनम्, एवं प्रकृत उभयोः परस्परम् अपेक्षा वर्तते। इतरेतराश्रय दोषः, एतद्दोषद्वयं निरस्तं कथं न वेति विभाषा, तत्र इतिकरणम् अत्र अनुवर्तते। इति ग्रहणं किमर्थं क्रियते? अर्थनिर्देशार्थं। नवा शब्दयोः इति ग्रहणे नवा शब्दार्थयोः, एवं अदर्शनमिति अदर्शन शब्दार्थः। एवं प्रथमदोषः परिहृतः। द्वितीयः दोषः इतरेतराश्रय दोषः, सोऽपि परिह्रियते। कथं? शब्दानां नित्यत्वम्। एवं शब्दानां नित्यत्वेन सतः एव अदर्शनस्य लोपसंज्ञा अपूर्वतया अत्र नैव क्रियते इति शब्दनित्यता मते इतरेतराश्रयदोषस्य प्रसक्तिः नास्ति। एवं रीत्या दोषद्वयं परिहृतम्। ततः अदर्शनं लोपः इत्युच्यते, तत्र दोषः आशङ्क्यते। कुत्र? स्वाभाविक अदर्शनं यत्र वर्तते तत्र लोपसंज्ञापत्तिः। स्वाभाविक अदर्शनम् औपगवः, तत्र अन्-प्रत्ययः दृश्यते। त्रपु, अत्र अन्-प्रत्ययः न दृश्यते, अतः अनः अदर्शनं वर्तते। तर्हि नेत्वप्रयुक्तं कार्यं प्राप्नुयात् इति दोषः उक्तः। स च दोषः वारितः। कथं वारितः? एतत् कार्यम् आङ्गिकं भवति, अतः अङ्गाधिकारस्थत्वेन एतस्य दोषस्य प्रसक्तिः नास्ति इति पाठ्यांशे विव्रियते। अनन्तरं क्विपः अदर्शनं। यत्र क्विपः दर्शनं न भवति तत्र लोपसंज्ञा, तदानीं तत्र तत्प्रयुक्तकार्यापत्तिः दोषः, सोऽपि परिहृतः। अनन्तरं ग्रामणीः प्रसक्तस्य इत्युक्तं किल। ग्रामणीः अनः प्रसङ्गे तुक्, अतः प्रसक्तिः वर्तते। अत्र तुगागमः कुतः न भवति? तदर्थं षष्ठ्यन्तस्य प्रसक्तस्य। एवं रीत्या अदर्शनम् इत्यत्र विचारः प्रवृत्तः। अन्यत् सूत्रं वर्तते प्रत्ययस्य लुक्ष्लुलुपः इति। तत्र प्रत्ययग्रहणं किमर्थम् इति प्रश्नः। लुक्ष्लुलुपः तावन्मात्रमेव भवतु इत्युक्तौ लुमते प्रत्ययग्रहणम् अप्रत्ययसंज्ञा प्रतिषेधार्थं। यदि लुक्ष्लुलुपः एतावन्मात्रं स्यात् तर्हि को वा दोषः? अप्रत्ययस्यापि लुक् श्लु लुप् एताः संज्ञाः प्राप्नुयुः। तस्य प्रतिषेधाय प्रत्ययग्रहणं कृतम्। एवं कंसीय पारशव्ययोः प्रकृतेः निवृत्तिः स्यात्। एवं कदाचित् गो शब्दस्य निवृत्तिः स्यात्। कुत्र? तद्धितलुकि इति दोषः प्रदर्शितः। तस्य वारणं कृतं। पुनः प्रत्ययग्रहणस्य किं प्रयोजनम् इति एवं रीत्या विचारः प्रवृत्तः। अदर्शनं लोपः। स्वं रूपं शब्दस्य शब्दसंज्ञा। लोके तावत् शब्दप्रयोगे तदर्थः गृह्यते। शब्दज्ञानेन
अर्थबोधः जायते। परन्तु अस्मिन् शास्त्रे यदि अर्धस्य ग्रहणं स्यात् तर्हि अग्नेर्ढक् इत्यादीनां तत्र वैयर्ध्यं स्यात्। कुतः? अर्धस्य प्रत्ययकरणं सुतराम् असङ्गतं कथं सङ्गच्छेत? एतादृश अनुपपत्या किमुक्तम्? अस्मिन् शास्त्रे लोकवत् अर्थस्य ग्रहणं नास्ति, किन्तु शब्दस्य स्वं रूपं शब्दस्य शब्दसंज्ञा इति स्वरूपस्यैव ग्रहणम्। इदानीम् अदर्शनं लोपः इत्युक्तं। यदि अदर्शनम् अदर्शनस्य लोपसंज्ञा क्तवतु निष्ठा क्त इति आनुपूर्व्याः निष्ठा संज्ञा, एवमेव अदर्शनशब्दस्य लोपसंज्ञा स्यात्। तद्वारणाय किं वक्तव्यं? लोपसंज्ञायाम् अर्धकरणम् अर्धस्य संज्ञा इति वक्तव्यम् इत्युक्तम्। अयमेकः आक्षेपः। अनन्तरम् इतरेतराश्रयञ्च इतरेतराश्रयदोषोऽपि प्रवर्तते। कथम् इतरेतराश्रयदोषः? सतः अदर्शनस्य संज्ञया भवितव्यम्। अदर्शनस्य यदि अदर्शनं तर्हि तस्य अदर्शनस्य लोपसंज्ञा, लोपसंज्ञया अदर्शनं गृह्यते। अतः संज्ञया अदर्शनम् अदर्शनस्य संज्ञा परस्पर अपेक्षा वर्तते। तदानीम् इतरेतराश्रयदोषः। एवं रीत्या अदर्शनं लोपः इत्यत्र दोषद्वयम् उक्तम्। दोषद्वयं परिह्रियते। न वेति विभाषा, तत्र इति शब्दः वर्तते। किमर्थं तत्र इति शब्दः गृहीतः? यदि इति शब्दः न स्यात् तर्हि नवाशब्दयोः विभाषा संज्ञा स्यात्। नवाशब्दार्थयोः विभाषा संज्ञा अपेक्ष्यते। तदर्थम् इति करणम्। अयम् इति शब्दः अत्रापि अयम् इति शब्दः प्रकृतेऽपि अनुवर्तते। अदर्शनं लोपः इत्यत्रापि अनुवर्तते। अदर्शनमिति लोपः, अदर्शनमिति अदर्शनशब्दार्थः लोपसंज्ञकः इति। एवं रीत्या प्रथमदोषः परिहृतः। द्वितीयदोषः इतरेतराश्रयदोषः। शब्दनित्यतावादिनः वैयाकरणाः। अतः शब्दानां नित्यत्वेन सतः अदर्शनस्य लोपसंज्ञा क्रियते, अपूर्वतया नास्ति। अतः इतरेतराश्रयदोषोऽपि अत्र न प्रसज्यते इति। एवं रीत्या दोषद्वयं परिहृतम्। इति शब्दानुवृत्त्या आद्यदोषः परिहृतः। शब्दानां नित्यत्वेन अत्र इतरेतराश्रयदोषोऽपि परिह्रियते। इतरेतराश्रयदोषः किमुक्तम्? अदर्शनस्य लोपसंज्ञा कर्तव्या, लोपसंज्ञया च अदर्शनम् अपूर्वतया अत्र निष्पाद्यते इति। अत्र अपूर्वं किमपि नास्ति, सर्वं सिद्धमेव। अतः अत्र इतरेतराश्रयदोषोऽपि न प्रसज्यते इति। इत्थं दोषद्वये परिहृते अन्यः दोषः उच्यते। अदर्शनस्य नाम अदर्शनशब्दार्थस्य लोपसंज्ञा इत्युक्तं। भवतु सर्वो हि शब्दः यः यस्य प्रयोगविषयः सः अन्यत्र न दृश्यते। राम रमधातोः घञ् प्रत्ययः, अत्र घञ् प्रत्ययः दृश्यते, अन्यत्र अयं प्रत्ययः न दृश्यते। योऽयं
घयन्तः न भवति तत्र अयं न दृश्यते, रमु इति प्रकृतिः तत्र न दृश्यते। अतः यः यस्य प्रयोगविषयः भवति सः तत्रैव दृश्यते, अन्यत्र न दृश्यते। तर्हि को वा दोषः इत्युक्तौ त्रपु जतु शब्दद्वयं स्वीकुर्मः। औपगवः औपगवः तत्र उपगोः अपत्यम् अन्दृश्यते। त्रपु जतु अत्र अणः दर्शनं नास्ति। अण् त्रपु जतु इत्यत्रापि दृश्यते त्रापुषं, त्रपु जतुनोः शुक्, शुगा अन्प्रत्ययः शुगागमश्च तत्र, परन्तु अत्र क्विबन्तस्थले अणः दर्शनं नास्ति। त्रपु जतु इदानीम् अणः अदर्शनं वर्तते किल, अदर्शनस्य लोपसंज्ञा, तर्हि प्रत्ययलोपे प्रत्ययलक्षणं, नित्वप्रयुक्तकार्यं प्राप्नुयात्। अण् नित्वप्रयुक्तकार्यम् इत्युक्तौ त्रपु अजन्तं भवति, अचोयिणिति वृद्धिः स्यात् इति दोषः। तस्य परिहारः उच्यते अचोयिणिति अङ्गस्य इति वर्तते, अचः इति अङ्गस्य विशेषणं, विशेषणत्वात् तदन्तविधिः, अजन्तस्य अङ्गस्य वृद्धिः भवति। अङ्गम् इत्युक्तौ किं, यस्मात् प्रत्ययविधिः तदादि प्रत्ययेऽङ्गम्। यः प्रत्ययः यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् प्रत्यये परे अङ्गसंज्ञं स्यात्। अर्थात् यः प्रत्ययः यस्मात् क्रियते, प्रत्ययकरणं तत्र अपेक्ष्यते। प्रत्ययः कृतः, तस्मिन् प्रत्यये परे पूर्वस्य अङ्गसंज्ञा। एवञ्च प्रकृते कुत्र त्रपु जतु, अत्र अणः विधानमस्ति वा, नास्ति। नितः विधानं नास्ति। यदि विधानं नास्ति तर्हि आङ्गं कार्यं नाम वृद्धिः कथं प्रवर्तते। अतः त्रपु इत्यादौ नित्वप्रयुक्तकार्यापत्तिः इति दोषः नास्ति। तर्हि भवतु, तदानीं त्रपु जतु इत्यत्र अणः अदर्शनेऽपि लोपसंज्ञायां वृद्धेः प्राप्तिः नास्ति, अजन्तस्य अङ्गस्य वृद्धिः, आङ्गकार्यं तत्र न प्रवर्तते। एवं रीत्या तत्र दोषः वारितः। इदानीं दोषान्तरमुच्यते अनाङ्गकार्यविषये। तर्हि क्विपः अदर्शनं, त्रपु इत्यत्र क्विपः दर्शनं नास्ति, तर्हि क्विपः अदर्शनस्य लोपसंज्ञा स्यात्। यदि लोपसंज्ञा तर्हि प्रत्ययलोपे प्रत्ययलक्षणं त्रपु इत्यस्य तुगापत्तिः दोषः। केन सूत्रेण तुक्, ह्रस्वस्य पितिकृति तुक्। इदानीं क्विपः अदर्शनस्य क्विप् न दृश्यते, क्विपः अदर्शनमस्ति, अदर्शनस्य लोपसंज्ञायां प्रत्ययलोपे प्रत्ययलक्षणं, तदानीं तन्निमित्तक तुगापत्तिः दोषः। परिहारः उच्यते षष्ठी स्थाने योग इति सूत्रे स्थाने इत्यनुवर्तते। स्थानं नाम प्रसंगः, प्रसंगे यत् अदर्शनं तस्य लोपसंज्ञा, प्रसंगे यत् अदर्शनम्, अत्र प्रसक्तिः नास्ति। यदि प्रसक्तिः नास्ति तर्हि
प्रसंगे नाम प्रसक्तस्य अदर्शनस्य लोपसंज्ञा प्रकृते तदभावात् लोपसंज्ञायाः आपत्तिः नास्ति इति। प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात्। प्रसक्तस्य इति कथं लभ्यते? स्थाने षष्ठी स्थाने योगा स्थाने इच् अनुवर्तते। स्थानं नाम प्रसंगः। एवञ्च प्रसक्तस्य यत् अदर्शनं तत् लोपसंज्ञं भवति। एवं रीत्या त्रपु इत्यत्र तुगापत्तिः वारिता वर्तते। इदानीं किं फलितं? प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात् इति। प्रसक्तस्य यत् अदर्शनं तस्य लोपसंज्ञा। तदानीं ग्रामणीः सेनानीः अत्र दोषः। ग्रामं नयति इति ग्रामणीः। ग्रामं नयति कर्मणि उपपदे कर्मण्यन् इति सूत्रेण अणः प्राप्तौ सत्यां क्विप् प्रत्ययः विधीयते। प्रकृते अणः प्राप्तौ सत्यां क्विपः विधानं वर्तते। तथा च प्रसक्तस्य अणः अदर्शनं वर्तते। तदानीं लोपसंज्ञा। यदि लोपसंज्ञा तदा प्रत्ययलोपे प्रत्ययलक्षणं णित्वप्रयुक्तकार्यं स्यात् इति दोषः। अयं दोषः परिह्रियते। कस्मिन् पक्षे आगतः? प्रसक्तस्य अदर्शनं लोपः इति सूत्रार्थनिरूपणे ग्रामणीः इत्यादौ अणः प्रसक्तेः सत्त्वेन लोपसंज्ञा स्यात् वृद्धिः प्राप्नुयात् इति। स च दोषः वार्यते षष्ठ्यन्तस्य प्रसक्तस्य अदर्शनम् इति वदामः। षष्ठ्यन्तस्य प्रसक्तस्य, न केवलं प्रसक्तस्य, षष्ठ्यन्तस्य इति। ग्रामणीः इत्यादौ कर्मण्यन् अण् प्राप्नोति। अणः प्रसंगे सत्सु द्विषद्रुहदुह इत्यादि सूत्रेण कः विधीयते? क्विप् प्रत्ययः विधीयते। एवञ्च अणः प्राप्तौ सत्यां क्विपः विधानं वर्तते प्रकृते। एवञ्च प्रसक्तस्य अणः अदर्शनं वर्तते सत्यं, परन्तु षष्ठ्यन्तस्य प्रसक्तस्य अदर्शनं नास्ति। कुतः नास्ति? षष्ठ्यन्तस्य प्रसक्तस्य इत्युक्तं। प्रकृते षष्ठ्यन्तः अणः इति। अणं बाधित्वा क्विप् प्रत्ययः केन सूत्रेण विधीयते? सत्सु द्विषद्रुहदुह इत्यादिना विधीयते। तस्मिन् सूत्रे अणः इति षष्ठ्यन्तं पदम् उपलभ्यते वा? नास्ति। नाम अणः षष्ठीनिर्दिष्टत्वं नास्ति। षष्ठीनिर्दिष्टत्वं नास्ति तर्हि अत्र लोपसंज्ञायाः प्राप्तिः नास्ति। षष्ठीनिर्दिष्टस्य प्रसक्तस्य यत् अदर्शनं तस्य लोपसंज्ञा। प्रकृते तदापत्तिः नास्ति इति। एतावत् पर्यन्तं किमुक्तं? प्रसक्तस्य आदर्शनम् इत्युक्तौ दोषः। तद्वारणाय षष्ठ्यन्तस्य प्रसक्तस्य इत्युक्तं। षष्ठ्यन्तस्य प्रसक्तस्य इत्युक्तौ ग्रामणीः तत्र दोषः वारितः। अन्यत्र दोषः प्रसज्यते इति आक्षेपः क्रियते। कुत्र? चाहलोपे ये वेत्यवधारणम् इति एकं सूत्रं, चादिलोपे विभाषा इति अन्यत् सूत्रं। पूर्वसूत्रं
నిషేధసూత్రం, ఉత్తరసూత్రం స్వరవిధాయకసూత్రం వికల్పేన. ప్రథమసూత్రం పశ్యామः. చాహలోపే ఏ వేత్యవధారణం. को वा अर्थः अस्य सूत्रस्य? चाहलोपे, चा अह एतयोः लोपे प्रथमवाक्योच्चारितं तिङन्तं नाम तिङन्तघटितं वाक्यद्वयं वर्तते इति चिन्तयामः. तत्र प्रथमवाक्योच्चारितं तिङन्तम् अनुदात्तं न भवति. कदा एवेत्यवधारणम् अर्थात अवधारणार्थक एव शब्द प्रयोगे. अवधारणार्थक एव शब्द प्रयोगे अह एतयोः च अह एतयोः लोपे प्रथमवाक्योच्चारितं यत् तिङन्तं वर्तते तस्य अनुदात्तः न भवति. किमुदाहरणम्? देव एव ग्रामं गच्छतु, देव एव अरण्यं गच्छतु इति उदाहरणं. देव एव ग्रामं गच्छतु, पुनः देव एव अरण्यं गच्छतु. अत्र च समुच्चयः वर्तते. देव एव ग्रामं गच्छतु, देव एव अरण्यं च गच्छतु. चार्थः वर्तते समुच्चयः अर्थात् चार्थः गम्यते, अतः चादिलोपः. चार्थः गम्यते इति धिया चादिलोपः. यदा चादिलोपः अवधारणार्थक एव शब्दप्रयोगः तदानीं नानुदात्तः अनुदात्तनिषेधः. अन्यत् सूत्रं वर्तते चादिलोपे विभाषा इति. अस्य सूत्रस्य को वा अर्थः? च वाहाहैवानां लोपे अर्थात चादीनां लोपे प्रथमा तिङ् विभक्तिः नाम प्रथमवाक्योच्चारिता तिङ् विभक्तिः विकल्पेन अनुदात्तत्वं भजते इति. अत्रापि चार्थः गम्यते, अतः चादिलोपः वर्तते. यदि चादिलोपः देव एव ग्रामं गच्छतु, देव एव अरण्यं गच्छतु, चादिलोपः वर्तते. कुतः? चार्थः गम्यते. एवं चेत् चादेः षष्ठी, परन्तु अत्र चादिलोपे इति सूत्रे चादेः षष्ठी निर्दिष्टत्वं नास्ति. भवता किमुक्तं? यत्र चादिलोपः प्रत्ययलोपे प्रत्ययलक्षणं. परन्तु चादिलोपः इत्युक्तौ लोपसंज्ञा कस्य भवति? षष्ठी निर्दिष्टस्य प्रसक्तस्य यत् अदर्शनं तस्य लोपसंज्ञा. इदानीं चादेः इति षष्ठ्यन्तं तत् निर्दिष्टं वा इति ज्ञातव्यं. कुत्र? चादिलोपे इति सूत्रे चादेः षष्ठी निर्दिष्टत्वं नास्ति. यदि षष्ठी निर्दिष्टत्वं नास्ति तर्हि चादेः लोपः इति नोक्तं, चार्थः गम्यते इति ज्ञायते. एवञ्च चादेः इति षष्ठी निर्दिष्टत्वाभावेन षष्ठी निर्दिष्टस्य प्रसक्तस्य अदर्शनस्य लोपसंज्ञाभावे षष्ठी निर्दिष्टत्वं नास्ति, तदानीं प्रसक्तस्य आदर्शनं लोपसंज्ञा नास्ति. यदि लोपसंज्ञा न भवेत् तर्हि निघातविकल्पः न स्यात्. अयं दोषः. कस्मिन् पक्षे? षष्ठी निर्दिष्टस्य प्रसक्तस्य इत्युक्तौ अयं दोषः उक्तः केनचित्. इदानीं षष्ठी निर्दिष्टवादी प्रसक्तादर्शनवादी उभौ वर्तेते.
షష్ఠీనిర్దిష్టస్య ప్రసక్తస్య అదర్శనం లోపసంజ్ఞం భవతి. ప్రసక్తస్యాదర్శనం లోపసంజ్ఞం భవతి ఇది పక్షద్వయం. షష్ఠీనిర్దిష్టవాదినః ఏకः పక్షः, ప్రసక్తాదర్శనవాదినः అన్యः పక్షः. ప్రసక్తాదర్శనవాది మతే ఆక్షేపः కృతः, షష్ఠీనిర్దిష్టవాదినः మతేపి ఆక్షేపः కృతः. ఇదానీం షష్ఠీనిర్దిష్టవాది ప్రసక్తాదర్శనవాదినం ఆక్షిపతి. షష్ఠీనిర్దిష్టస్య మన్మతే దోషः ఉక్తः భవతు, పరంతు భవన్మతరీత్యా అత్ర నిఘాతः కథం? ఛాదిలోపः ప్రత్యయలోపే ప్రత్యయలక్షణం అపేక్ష్యతే. ఛాదీనాం శాస్త్రతః ప్రసక్తిः నాస్తి. ప్రసక్తస్య అదర్శనం ఇది భవతా ఉచ్యతే. శాస్త్రతః ప్రసక్తేరభావేన కథం లోపసంజ్ఞా భవన్మతరీత్యా కథం నిఘాతः సిద్ధ్యతి ఇది షష్ఠీనిర్దిష్టవాది ఆక్షేపం కృతవాన్. ప్రసక్తాదర్శనవాదినः ఉపరి అయం ఆక్షేపः. ఏవం స్థితే ప్రసక్తాదర్శనవాది సమాదధాతి శబ్దతః ప్రసక్తిః ఇతి నియమः న. ప్రసక్తస్య అదర్శనం ఇత్యుక్తం. ప్రసక్తిః శబ్దతః ప్రసక్తిర్వా అర్థతః ప్రసక్తిర్వా ఇది తత్ర అయమేవ గ్రాహ్యः, శబ్దతః ప్రసంగ ఏవ గ్రాహ్యः ఇది నియమः నాస్తి. అర్థతోపి ప్రసక్తిः తత్ర గృహ్యతే, ప్రకృతే చార్థः గమ్యతే. ఏవంచ అర్థతః ప్రసక్తస్య అదర్శనం అస్తి. అర్థతః ప్రసక్తస్య అదర్శనం వర్తతే, అత ఏవ ప్రసక్తస్య అదర్శనం లోపసంజ్ఞం భవతి. లోపసంజ్ఞాయాः సత్వేన మన్మతే నిఘాతः సిద్ధ్యతి ఇది దోషం వారితవాన్ కః? ప్రసక్తాదర్శనవాది. అన్యత్ సూత్రం ఇదానీం విచార్యతే. ప్రత్యయస్య లుక్ష్లు లుపః ఇది. ప్రత్యయస్య లుక్ శ్లు లుపః. లుక్ పదేన యత్ర ప్రత్యయస్య అదర్శనం తత్ర తస్య అదర్శనస్య లుక్ ఏవమేవ లుప్ ఏవమేవ శ్లు ఇది సంజ్ఞాః అనేన సూత్రేణ క్రియంతే. అత్ర ఆక్షేపः క్రియతే. ప్రత్యయస్య ఇతి ప్రత్యయగ్రహణం కిమర్థం? ప్రత్యయస్యేతి మాస్తు, లుక్ శ్లు లుపః తావన్మాత్రం భవతు. తర్हि యత్ర అదర్శనం తత్ర లుక్ ఇతి సంజ్ఞా, శ్లు ఇతి సంజ్ఞా, లుప్ ఇతి సంజ్ఞా. కస్య అదర్శనం इति प्रश्नः जायते। यत्र यत्र लुक् लुप् श्लुः एते विधीयते, यत्र लुग् विधीयते श्लुः विधीयते लुप् विधीयते तत्र सर्वत्रापि प्रत्ययस्यैव अदर्शनं वर्तते। अतः प्रत्ययस्य अदर्शनम् इति पृथक् कथन आवश्यकता नास्ति। कुत्र न्यक्षत्रियार्षयितो लुग् अनियोः, कस्य अदर्शनम् अत्र? प्रत्ययस्य अदर्शनम्। एवञ्च लुक् इत्युक्तौ अत्र अनियोः इति साक्षात् निर्दिष्टत्वेन प्रत्ययस्यैव लुक्। एवं लुग्वा दोहदेह तत्र सूत्रे सस्य इति अनुवर्तते। सस्य लुक् इत्युक्तौ तत्रापि निर्दिष्टः। अतः किमर्थं प्रत्ययग्रहणम् इति
आक्षेपः तस्य समाधानम् उच्यते लुमति प्रत्ययग्रहणम् अप्रत्ययसंज्ञा प्रतिषेधार्थम् इति। लुमति प्रत्ययस्य लुक्ष्लुलुपः तत्र प्रत्ययस्य इत्युक्तं प्रत्ययग्रहणम् अप्रत्ययसंज्ञा प्रतिषेधार्थम्। यत्र अप्रत्ययस्य अदर्शनं वर्तते तत्र लुगादिसंज्ञावारणाय प्रत्ययग्रहणं कृतं। प्रत्ययस्य यत्र अदर्शनं तत्रैव लुगादिसंज्ञाः, अप्रत्ययस्य यत्र अदर्शनं तत्र लुगादिसंज्ञाः मा भूवन् इति बोधाय किं कृतं तत्र प्रत्ययग्रहणं कृतम्। अप्रत्ययसंज्ञा प्रतिषेधार्थम् अप्रत्यय अविद्यमानः प्रत्ययः यस्मिन् तत् अप्रत्ययम् अन्यपदार्थः अदर्शनम् अप्रत्ययः अविद्यमानः प्रत्ययः यस्मिन् तत् अप्रत्ययम् अर्थात् यत्र अविद्यमानः प्रत्ययः यत्र स्थले प्रत्ययस्य दर्शनं नाम प्रत्ययस्य अदर्शनं न किन्तु तदतिरिक्तस्य तस्य संज्ञाप्रतिषेधार्थं प्रत्ययग्रहणं कृतं। प्रत्ययभिन्नस्य यत्र अदर्शनं विधीयते लोपः विधीयते तत्र लुक् श्लु लुप् एताः संज्ञाः मा भूवन्। लुक्पदेन यत्र प्रत्ययभिन्नस्य अदर्शनं तत्र लुक् संज्ञा मा भूत्। यत्र लुप् पदेन प्रत्ययभिन्नस्य अदर्शनं तत्र लुप् संज्ञा मा भूत्। यत्र श्लुपदेन प्रत्ययभिन्नस्य अदर्शनं तत्र श्लु संज्ञा मा भूत्। तदर्थं प्रत्ययग्रहणं कृतं। नाम लुगादिशब्दैः यत्र प्रत्ययस्य अदर्शनं तत्रैव लुगादिसंज्ञाः इति। प्रत्ययग्रहणस्य अन्यत् प्रयोजनम् उच्यते। तद्धितलुकि गो निवृत्त्यर्थम्। तद्धितप्रत्ययस्य लुक् तदनन्तरं कस्यचित् लुक् क्रियते तदानीं गो इत्यस्य निवृत्तिः स्यात् इति। उदाहरणं पश्यामः। पञ्चेन्द्रः दृष्टान्तः। पञ्चेन्द्रः पञ्च इन्द्राण्यः देवताः यस्य। तद्धितार्थे विषये तद्धितार्थोत्तरपदसमाहारे च समासः। सस्य देवता अन्प्रत्ययः। ततः अत्र विशेषः एवं वर्तते लुक् तद्धितलुकि तद्धितप्रत्ययस्य लुग् अनन्तरं लुक् इत्युक्तं तत्र कस्य लुक् गोस्त्रियोरुपसर्जनस्य तस्मात् सूत्रात् गोस्त्रियोः इति समुदायः अनुवर्तते। अतः गोः लुक् भवति स्त्री प्रत्ययस्य च लुक् भवति इत्यर्थः इति चिन्तयामः। तत्र यथा स्त्री प्रत्ययस्य लुक् पञ्च इन्द्राण्यः इन्द्राणी इन्द्रवरुणभवशर्व किल स्त्री प्रत्ययः आनुगागमश्च तत्र तद्धितप्रत्ययानन्तरं द्विगोर्लुगनपत्ये तद्धितप्रत्ययस्य लुक् कृतः। लुक् तद्धितलुकि अनेन सूत्रेण स्त्रीप्रत्ययस्य लुक्। पञ्चेन्द्रः इन्द्राणी इन्द्र पञ्चेन्द्रः अयं दृष्टान्तः। एवं प्रकृते पञ्चभिः गोभिः क्रीतः
तद्धितार्थे विषये समासः कृतः। पंच गो तेन क्रीतं, क्रीतार्थे ठक् प्रत्ययः। ततः अध्यर्थपूर्वात् द्विगोः लुगसंज्ञायां तेन सूत्रेण ठक् प्रत्ययस्य लुक्, लुगनन्तरं लुक् तद्धितलुकि पंच गो। अत्र तद्धितलुकि लुक् नाम गो शब्दस्य लुक् प्राप्नोति। एतद्वारणाय किमुक्तं? प्रत्ययग्रहणं कृतं। नाम लुकि, लुक् तद्धितलुकि, लुक्, लुक् नाम प्रत्ययस्यैव लुक्, प्रत्ययस्य लुक् श्लुलुपः, प्रत्ययादर्शनस्यैव लुक् संज्ञा, न तु प्रत्ययभिन्नादर्शनस्य। एवञ्च अत्र गोः लुक् प्राप्नोति। तद्वारणाय किं कर्तव्यं? प्रत्ययग्रहणम् आवश्यकं। प्रत्ययस्य लुक् श्लुलुपः इति प्रत्ययग्रहणं कृतं। यदा प्रत्ययग्रहणं कृतं तदानीं प्रत्यय अदर्शनस्यैव लुक् संज्ञा, प्रत्यय अदर्शनस्य लुक् संज्ञायां लुक् भवति इत्युक्तौ कस्य भवति? प्रत्ययस्यैव लुक् भवति, न तु गोः। एवञ्च पंचभिः गोभिः क्रीतः इत्यत्र पंचगो इत्यवस्थायां गो इति शब्दस्य लुगापत्तिः नास्ति, लुक् तद्धितलुकि। यथा पंचेन्द्रः इत्यत्र तद्वत् अत्र लुगापत्तिः नास्ति। अन्यत् प्रयोजनमुच्यते कंसीय परशव्ययोश्च लुकि प्रकृतिनिवृत्त्यर्थं। कंसीय परशव्य शब्दद्वयं, तत्र लुकि प्रकृतिभागस्य लोपः प्राप्नोति, तस्य निवृत्त्यर्थं किं वक्तव्यं? प्रकृतिग्रहणं कर्तव्यम् इति। कंस शब्दः उदाहरणे स्पष्टं भवति। कंस तस्मै हितं, तेन सूत्रेण छप् प्रत्ययः, छप् प्रत्ययस्यादेशे कंसीयः। कंसीय परशव्ययोश्च लुक् इति एकं सूत्रम्। कंसीय परशव्ययोश्च लुक् अर्थात् कंसीय परशव्य शब्दाभ्यां ययि प्रत्ययः भवति, ऐ प्रत्ययः भवति। ततः छयतोश्च लुगपि भवति। कंसीय इति शब्दः निष्पन्नः। विकारार्थे कंसीय परशव्ययोश्च इति सूत्रं वर्तते। तेन सूत्रेण ययि प्रत्ययः, छस्य लुक्, लुकि कांस्यम् इति रूपं भवति। कंस शब्दात् हितार्थे छप् प्रत्यये, ततः विकारार्थे ययि प्रत्यये छप् प्रत्ययस्य लुकि कांस्यम् इति। अत्र दोषः कः इति अग्रे आगच्छति। अनन्तरं परशु शब्दः, ततः हितार्थे उगवादिभ्यो यत्, उगवादिभ्यः यत् प्रत्ययः। अत्र परशु ततः यत् प्रत्यये परशव्य, ऊर्गुणः गुणः हवादेशः। तदनन्तरं कंसीय परशव्ययोश्च लुक्, तेन सूत्रेण परशव्य शब्दात् ऐ प्रत्ययः। ऐ प्रत्यये अनेनैव सूत्रेण छयतोश्च लुक् किल, अतः ययः लुक्। किं रूपं भवति? पारशवः इति। इदानीं दोषः उच्यते। एतावत्पर्यन्तं प्रक्रिया उक्ता, इदानीं दोषः उपपाद्यते। अत्र कस्य लोपः इष्यते? छप्रत्ययस्य ययः।
कांस्यं तत्र च प्रत्ययस्य पारशवः इत्यत्र ययः इदानीं कंसीय परशव्ययोश्च लुक् इत्युक्तौ प्रत्ययग्रहणं नास्ति तर्हि तत् प्रकृतेरपि लोपः प्राप्नोति प्रकृतेः कंस अथवा परशु लोपः प्राप्नोति अतः प्रत्ययग्रहणं कृतं प्रत्ययस्यैव लोपः न तु प्रकृतेः एवञ्च चयतोः लोपः न तु तत्प्रकृतेः इति दोषः वारितः इदानीं दोषद्वयं वार्यते गोनिवृत्त्यर्थं प्रत्ययग्रहणं नापेक्ष्यते कुतः लुक् तद्धितलुकि इति सूत्रे गोस्त्रियोरुपसर्जनस्य इति सूत्रात् स्त्रियाः इति एकदेशस्यैव अनुवृत्तिः पूर्वं किमुक्तं गोस्त्रियोः इति सम्पूर्णम् अनुवर्तते इत्युक्तम् इदानीं समाधीयते यदि सम्पूर्णस्य अनुवृत्तिः तर्हि गो इत्यस्य लोपः स्यात् परन्तु पञ्चगुः पञ्चभिः गोभिः क्रीतः गोनिवृत्त्यर्थम् इदानीम् आवश्यकता नास्ति गोस्त्रियोरुपसर्जनस्य इति सूत्रे गोस्त्रियोः इति पदं वर्तते तत्र सम्पूर्णस्य अनुवृत्तिः नास्ति केवलं स्त्रियाः इति एकदेशस्यैव अनुवृत्तिः गोस्त्रियोः एकदेशस्य अनुवृत्तिः अथवा योगविभागः अत्र क्रियते गोरुपसर्जनस्य इति एकः योगः स्त्रियाः अपरः योगः एवञ्च स्त्रियाः इति योगः अत्र अनुवर्तते गोः इति निवर्तते तथा च अत्र गोः निवृत्तिः एवं प्रकृतेः निवृत्तिः इति दोषद्वयं नास्ति कंसीय परशव्ययोः द्वितीयः दोषः अयमपि परिह्रियते कथं क्षयतोः इति विशिष्टनिर्देशः तत्र क्रियते कंसीय परशव्ययोः क्षयतोः लुक् इति विशिष्टनिर्देशः कर्तव्यः एवञ्च छ प्रत्ययस्यैव लुक् भवति ऐ प्रत्ययस्यैव लुक् भवति प्रकृतेः लुगापत्तिः नास्ति इति कंसीय परशव्ययोः कथं तत्र कंसीय परशव्ययोः यययो लुक् च इति किल सूत्रं कंसीय परशव्ययोः यययौ लुक् च तस्मिन् सूत्रे क्षयतोः इति विशिष्टनिर्देशः तत्रापि कार्यः एवञ्च यययौ भवतः क्षयतोः लुगपि भवति कमेः सह औणादिकसूत्रं तेन सूत्रेण कमधातोः सप्रत्ययः विधीयते कंसः एवं आङ् परयोः खनिश्रुभ्यां डिच्य अन्यत् उणादिसूत्रं परान् शृणाति अनेन उणादिसूत्रेण श्रुधातोः उप्रत्यये परशुः इति रूपम् इदानीम् उच्यते प्रत्ययग्रहणमस्ति प्रत्ययग्रहणे सत्यपि कंसः इत्यत्र सप्रत्ययः वर्तते परशुः उप्रत्ययः वर्तते तयोः लोपः प्राप्नोति तन्निवृत्त्यर्थं विशिष्टनिर्देशः आवश्यकः न केवलं कंसीय परशव्यस्थले किन्तु औणादिक प्रत्ययस्य नाम सप्रत्ययस्य एवं परशुः इत्यत्र उप्रत्ययस्य लोपः प्राप्नोति प्रत्ययग्रहणे कृतेपि अतः विशिष्टनिर्देशः अवश्यं वक्तव्यः
कृते विशिष्टनिर्देशे चयतोरेव लुक् भवति। अतः कंसीय परशव्ययोः ययौ लुक् च इत्यत्र चयतोः इति विशिष्टनिर्देशः अपेक्ष्यते इति विशिष्टनिर्देशवादिनः आशयः। विशिष्टनिर्देशपक्षः दूष्यते। कथम्? उणादयः अव्युत्पन्नानि प्रातिपदिकानि इति। कंसायते कमधातोः सप्रत्ययः परशुः श्रुधातोः वुप्रत्ययः इति एवमुक्तं। परन्तु उणादयः अव्युत्पन्नानि प्रातिपदिकानि। व्युत्पत्तिः कमधातोः सप्रत्ययः इति व्युत्पत्तिः कर्तुं न शक्यते। अतः प्रत्ययग्रहणे कृतेपि सप्रत्ययस्य लोपः कुतो न भवति इति शङ्कायाः अपेक्षः नास्ति। अतः विशिष्टनिर्देशपक्षः मास्तु इति विशिष्टनिर्देशपक्षः दूषितः। इदानीं कंसीयपरशव्य तत्र ययि प्रत्ययः ऐं प्रत्ययः भवतु नाम तत्र लुक् इत्युक्तं लोपः कस्य भवति? प्रकृतेः प्राप्नोति। तन्निवृत्त्यर्थं प्रत्ययग्रहणं कर्तव्यम् इति एकः पक्षः। चयतोः इति विशिष्टनिर्देशः कर्तव्यः इति अपरः पक्षः। अनयोः पक्षयोः कः पक्षः ग्राह्यः? विशिष्टनिर्देशः वा प्रत्ययग्रहणं वा इत्युक्तौ उभयं न कर्तव्यम् इत्यभिप्रायेण कश्चन समादधाति उक्तं वा एतस्य समाधानमुक्तम् इति। समाधानं कुत्र उक्तम् इत्युक्तौ अत्र नास्ति, अन्यत्र उक्तम्। अन्यत्र इत्युक्तौ कुत्र? ञाप्रातिपदिकात् इति सूत्रे। तत्र किमुक्तम् इत्युक्तौ ञाप्रातिपदिकादित्यत्र ञाप्रातिपदिकग्रहणं कृतम्। किमर्थम् इत्युक्तौ अङ्गपदसंज्ञार्थं। नाम ञाप्रातिपदिकस्य अङ्गसंज्ञा भसंज्ञा पदसंज्ञा। तदनन्तरं यच्छयोश्च लुगर्थं यच्छयोश्च ञाप्रातिपदिकग्रहणं कुतः किमर्थम् उक्तं? द्वितीयं प्रयोजनम् उच्यते। यच्छयोश्च लुगर्थं यत् च अनयोरेव लुक् भवतु एतदर्थं। प्रातिपदिकस्य मास्तु, प्रातिपदिकस्य लुग्वारणम् इति। प्रकृते कंसीय परशव्ययोः प्रातिपदिकात् परस्य लुग् भवति। कंसीय शब्दात् परः ययि प्रत्ययः तस्य लुग् भवति वा? न। विधानं व्यर्थं स्यात्। ययि कृतः पुनः लोपः इत्युक्तौ यययोः विधानं व्यर्थं स्यात्। विधानसामर्थ्यात् लुक् न भवति। उणादीनि व्युत्पन्नानि प्रातिपदिकानि इति पक्षं स्वीकुर्मः। तदानीं कंस सप्रत्ययः परशु उप्रत्ययः अयं प्रातिपदिकात् परः न भवति। कमधातोः परः। कंस इति प्रातिपदिकात् परत्वं नास्ति। तर्हि परिशेषात् कंसीय इत्यस्मात् परशव्य इत्यस्मात् परः यः वर्तते कंसीय परशव्य एतत् सम्बन्धिनोः छयतोः लुग् भवति। एतत् सम्बन्धिनोः इत्युक्तौ कंसीय परशव्य इत्यवयवः यत् प्रातिपदिकं कंसीय इत्यवयव प्रातिपदिकं कंस। परशव्य एतत् सम्बन्धि प्रातिपदिकं परशु। ततः परः च प्रत्यय एव भवति। यत् प्रत्यय एव भवति तयोरेव लुक् इति। एवं समाधाय
अयं दोषः वारितः। तर्हि प्रत्ययग्रहणस्य यत् प्रयोजनमुक्तं कंसीयपरशव्या इति एतदपि प्रयोजनं निरस्तं वर्तते। इदानीम् उच्यते षष्ठीनिर्देशार्थं प्रत्ययग्रहणं कर्तव्यम्। अर्थात् यत्र प्रत्ययः प्रथमानिर्दिष्टः वर्तते तत्र तस्य षष्ठ्यन्तत्वं कल्पनीयम्। तदर्थम् अत्र प्रत्ययस्य इति। यदा प्रत्ययस्य इति षष्ठ्यन्तं भवति तत्र नाम प्रथमानिर्दिष्टः षष्ठ्यन्तं भवति तदानीं षष्ठीस्थाने योग इति स्थाने इति लभ्यते प्रत्ययस्य स्थाने इति। यदि प्रत्ययस्य इति षष्ठ्यन्तं नास्ति तदानीं स्थाने ग्रहणं तत्र न भवेत्। कुत्र दोषः? जनपदे लुप्, जनपदे लुप्, जनपदवाचिनि परे तदव्यवहितपूर्वस्य लुक् स्यात् इत्यर्थः। इदानीं शोभनाः पञ्चालाः प्रत्ययस्य इति नास्ति तदानीं जनपदवाचिनि तदव्यवहितपूर्वस्य लुक् इत्युक्तौ कस्य लुक् भवेत्? शोभनशब्दस्यापि लुगापत्तिः। तद्वारणाय किमुच्यते? प्रत्ययस्य प्रत्ययग्रहणं कर्तव्यं। प्रत्ययस्य इति किं करोति? यत्र यत्र प्रथमान्तं वर्तते तत्र तत्र प्रथमान्तं षष्ठ्यन्तत्वेन विपरिणम्यते, तेन स्थाने इत्यर्थः लभ्यते। इदानीं प्रत्ययग्रहणं पुनः निराचष्टे। कथं? षष्ठीनिर्देशार्थं प्रत्ययस्य इत्युच्यते, परन्तु लुग्विधायकानि यानि सूत्राणि वर्तन्ते तत्र सर्वत्र षष्ठी उच्चारिता। ययोः अधिप्रभृतिभ्यः शपः सर्वत्र स्थाने इति लभ्यते, अतः प्रत्ययग्रहणं मास्तु इत्युक्तौ प्रत्ययग्रहणवादी यत्र षष्ठीनिर्दिष्टं न वर्तते तादृशं लक्ष्यं प्रदर्शयति। जनपदे लुप्, अत्र षष्ठीनिर्दिष्टं नास्ति तदर्थं प्रत्ययग्रहणं कर्तव्यम्। एवं स्थिते प्रत्याख्याता वदति प्रत्ययस्य इति मास्तु, अर्थात् प्रत्ययग्रहणं मास्तु। तर्हि कथं लभ्यते? प्रत्ययः परश्च प्रत्ययः इति वर्तते, प्रत्ययः इति पदम् अनुवर्तते, अतः प्रत्ययस्य लुक्ष्लुलुपः इति सूत्रे प्रत्ययग्रहणं मास्तु इति। एवं स्थिते प्रत्ययग्रहणवादी पुनः आक्षिपते। अनुवृत्तिः इति भवता उच्यते, प्रत्ययः इति अनुवर्तते, तर्हि प्रथमान्तमेव भवति। यदि प्रथमान्तं स्थाने इत्यर्थः नैव लभ्यते इति प्रत्ययग्रहणवादी आक्षिपति। तदानीं प्रत्याख्याता वदति न्याप्रातिपदिकात् इति सूत्रं वर्तते, तस्मात् सूत्रात् प्रातिपदिकात् इति पदम् अनुवर्तते। प्रातिपदिकात् इति पञ्चम्यन्तं, पञ्चमी प्रथमायाः षष्ठीं प्रकल्पयति, अतः कुत्र प्रत्ययः इति प्रत्ययस्य इति भवत्येव, अतः प्रत्ययग्रहणं मास्तु इत्युक्तौ पुनः प्रयोजनवादी कथयति प्रत्ययविधौ पञ्चम्यः षष्ठीं नैव प्रकल्पयन्ति, अर्थात् प्रत्ययविधौ पञ्चम्याः षष्ठीप्रकल्पकत्वं न वर्तते किल इत्युक्तौ प्रत्याख्यानवादी कथयति जनपदे लुप् अनेन प्रत्ययः विधीयते वा? नायं प्रत्ययविधिः, अतः षष्ठीप्रकल्पकत्वं भवत्येव, अतः प्रत्ययस्य इति मास्तु।